किं किं प्रतिज्ञाभासाः उक्ताः। इदानीं हेतुदोषाः तत्रैव असिद्धेरपि अन्तर्भावः कृतः, तद् नाम आशयासिद्धेरपि। पूर्वदिने तद्विषये चिन्ता कृता खलु। आशयासिद्धेः अत्रैव अन्तर्भावः अस्ति। इदानीं व्याप्तः साधनधर्मो हेतुः, व्याप्तः व्याप्तिविशिष्टः, साधनधर्मः, धर्मः इत्युक्ते पक्षनिष्ठत्वात् धर्मत्वं वक्तव्यं। तथैव साधनस्य धर्मः तथा किमपि नास्ति, पक्ष आदाय तथा उच्यते। साधनधर्मः हेतुः इति। अत्र इदानीं व्याप्त्यभावे वा अथवा पक्षनिष्ठत्वाभावे वा पक्षाभावे वा एवं तत् ज्ञानाभावे वा हेत्वाभासत्वं भवति इति उच्यते। तदेव अग्रे आगच्छति। असिद्धो विरुद्धो अनैकान्तिको असाधारणश्चेति चत्वारस्तदाभासाः हेत्वाभासाः। विरुद्धः अनैकान्तिकः असाधारणः असिद्धः इति। तत्र भेदाः सन्ति। इदानीं किम् अनैकान्तिकस्य असाधारणस्य च भेदः वर्तते इति। भेदः इत्युक्ते तार्किकमते अनैकान्तिके एव असाधारणस्यापि अन्तर्भावः। इत्युक्ते व्यभिचारी साधारणः असाधारणः अनुपसंहारी एतत् त्रयं किम् अनैकान्तिके अन्तर्भवति इति तेषां मतम्। अत्र तथा नास्ति, भेदः वर्तते इति स्वीकृतम्। एवं सत्प्रतिपक्षस्य अत्र अन्तर्भावः नास्ति। एवं बाधस्तु किं प्रतिज्ञादोषत्वेन गतम् इति कृत्वा अत्र चत्वारस्तदाभासाः हेत्वाभासाः इति। असिद्धो विरुद्धो अनैकान्तिको असिद्धः विरुद्धः अनैकान्तिकः असाधारणः इति। तत्र असिद्धः उच्यते हेतोर्व्याप्तिमतः पक्षसम्बन्धित्वेन वेदनं सिद्धिरित्युच्यते हेतुसम्पूर्तिस्तावदैव हि। हेतोः व्याप्तिमतः पक्षसम्बन्धित्वेन वेतनं, व्याप्तिमतः हेतोः पक्षसम्बन्धित्वेन वेतनमेव सिद्धिः, तस्य अभावः असिद्धिः इति। अत्र व्याप्तिमत्वाभावो वा पक्षसम्बन्धित्वाभावो वा तद्वेदनाभावो वा असिद्धिः भवितुमर्हति। तेषाम् एकतमांशस्य अप्यभावे स्याद् असिद्धता हेतोर्व्याप्तेश्च पक्षस्य सम्बन्धस्य गृहस्य च। हेतोः व्याप्तेरभावे पक्षस्य अभावे पक्षसम्बन्धस्य अभावे एतेषां ग्रहस्य अभावे च असिद्धिः इति दोषः भवति इति। क्रमेण उदाहरणानि उच्यन्ते। तत्र हेतुस्वरूपस्यैव असिद्धो स्वरूपासिद्धिः। हेतुस्वरूपस्यैव असिद्धिः इत्युक्ते तत् स्वरूपमेव अप्रसिद्धं चेत् तत्र स्वरूपासिद्धिरित्युच्यते। हेतुस्वरूपम् अप्रसिद्धं चेत् नैयायिकरीत्या नास्ति अत्र। तस्य उदाहरणं यथा बुद्धो मोहरहितः सर्वज्ञत्वात् इत्यत्र सर्वज्ञत्वं नाम न अस्माकं क्वचित् सिद्धं। सर्वज्ञत्वमिति हेतुः स्वरूपेण असिद्धः इति, तस्य स्वरूपमेव असिद्धम् इति कृत्वा अत्र हेतोः स्वरूपासिद्धिदोषः वर्तते इति। यथा बुद्धो मोहरहितः सर्वज्ञत्वात्, सर्वज्ञत्वं नाम न अस्माकं क्वचित् सिद्धं, सर्वज्ञत्वं कस्यापि लोके सिद्धं नास्ति इति कृत्वा सर्वज्ञत्वरूपहेतुः असिद्धः इति। एवम् ईश्वरस्य अनङ्गीकारात् एवम् अस्य विशेषणासिद्धो विशेष्यासिद्धः इति च द्वौ भेदौ भवतः। स्वरूपासिद्धेरेव विशेषणासिद्धिः विशेष्यासिद्धिः इति भेदद्वयम्, अथवा विशेषणासिद्धः हेतुः विशेष्यासिद्धः हेतुः इति हेतोः भेदः। कथम् इत्युक्ते
इदानीं अत्रैव उदाहरणमस्ति आद्यो यथा बुद्धो धर्मोपदेष्टा सर्वज्ञत्वे सति शरीरित्वात् हेतौ विशेषणं यदि असिद्धं चेत् तत्र विशेषणासिद्धिः विशेष्यं यदि असिद्धं चेत् तत्र विशेष्यासिद्धिः इति बुद्धो धर्मोपदेष्टा सर्वज्ञत्वे सति शरीरित्वात् इत्यत्र शरीरित्वं प्रसिद्धमस्ति किन्तु सर्वज्ञत्वरूपविशेषणम् असिद्धम् इति कृत्वा विशेषणस्वरूपम् असिद्धम् इति कृत्वा विशेषणासिद्धिः अन्त्यस्तु शरीरित्वे सति सर्वज्ञत्वात् इति अत्र शरीरित्वरूपविशेषणं प्रसिद्धं किन्तु सर्वज्ञत्वरूपविशेष्यम् अप्रसिद्धम् इति कृत्वा विशेष्यासिद्धिः इति दोषः इति वा अन्त्यो यथा बुद्धो धर्मोपदेष्टा सर्वज्ञत्वे सति शरीरित्वात् इति अन्यस्तु शरीरित्वे सति सर्वज्ञत्वात् इति स्वरूपासिद्धिः इदानीं व्याप्यत्वासिद्धिः व्याप्त्यभावे व्याप्यत्वासिद्धः इति हेतोः व्याप्त्यभावे व्याप्यत्वासिद्धः इति दोषयुक्तः भवति हेतुः यथा क्रतुहिंसा अधर्मः हिंसात्वात् इति अत्र सोपाधिकत्वादेव हेतौ व्याप्त्यभावः वर्तते तस्मात् किं व्याप्यत्वासिद्धः इति किं हिंसात्वरूपहेतुः दुष्टः अत्र सोपाधिकत्वात् व्याप्त्यभावः पक्षाभावे तु आशयासिद्धः अत्र पक्षाभावे इत्येव उक्तं तर्हि पक्षतावच्छेदकस्य अभावे वा तदवच्छिन्नस्य सर्वांशेन अभावे वा आशयासिद्धिरेव भवति इति वक्तुं शक्यते इति भाति पक्षाभावे तु आश्रयासिद्धः यथा गगनकुसुमं सुरभि कुसुमत्वात् हेतु अत्र कुसुमत्वरूपहेतुः प्रसिद्धः तत्र सुरभि नाम व्याप्तिरपि वर्तते किन्तु गगनकुसुमम् इति पक्षः असिद्धः इति कृत्वा आश्रयासिद्धः इति दोषः पक्षे वृत्तित्वं न पक्षस्यैव असिद्धिरत्र उच्यते आश्रयासिद्धिरित्यनेन यथा गगनकुसुमं सुरभि कुसुमत्वादिति हेतोः पक्षसम्बन्धाभावे सम्बन्धासिद्धः इति पक्षसम्बन्धस्य अथवा पक्षवृत्तित्वाभावे किं सम्बन्धासिद्धः इति असिद्ध्यन्तरम् इति वा इत्युक्ते नैयायिकैः एतादृश नाम पक्षसम्बन्धाभावे एव आशयासिद्धः इत्युच्यते अत्र तथा नास्ति आशयासिद्धो नाम पक्षस्यैव अभावः तत्सम्बन्धस्य अभावः अन्यः दोषः इति हेतोः पक्षसम्बन्धाभावे सम्बन्धासिद्धः यथा शब्दोऽनित्यः चाक्षुषत्वात् इति चाक्षुषत्वं प्रसिद्धं वर्तते शब्दस्यापि प्रसिद्धिर्वर्तते शब्दे चाक्षुषत्वं नास्ति इति कृत्वा पक्षसम्बन्धस्य अभावः वर्तते हेतोः इति कृत्वा सम्बन्धासिद्धः हेतुः शब्दो अनित्यः चाक्षुषत्वादिति यस्य तु पक्षैकदेशे सम्बन्धः नास्ति सः भागासिद्धः इति यस्य हेतोः पक्षैकदेशे सम्बन्धः वर्तते पक्षैकदेशे सम्बन्धः नास्ति तस्य हेतोः भागासिद्धः इति दोषः भागासिद्धिः इति दोषः स एव पक्षव्याप्त्यभावात् व्याप्त्यसिद्धः इत्यपि क्वचिदुच्यते तत्र पक्षैकदेशे नास्ति इति कृत्वैव पक्षव्याप्त्यभावात् पक्षे वृत्तित्वं नास्ति इति कृत्वा व्याप्त्यभावादेव व्याप्त्यसिद्धः इत्यपि उच्यते इति यथा वेदाः पौरुषेयाः उपाख्यानात्मकत्वात् इति अत्र पक्षैकदेशे वृत्तित्वं नाम वेदस्य कुत्रचित् उपाख्यानात्मकत्वं वर्तते सर्वांशेन नास्ति तर्हि पक्षैकदेशे सम्बन्धः वर्तते पक्षैकदेशे सम्बन्धः नास्ति किमस्ति उपाख्यानात्मकत्वं पक्षैकदेशसम्बन्धाभावात् अत्र भागासिद्धिः वर्तते इति वेदाः पौरुषेयाः उपाख्यानात्मकत्वात् इति यदा तु विशेषणस्य विशेष्यस्य वा पक्षसम्बन्धो नास्ति तदा विशेषणासिद्धः विशेष्यासिद्धौ भवतः विशेषणासिद्धविशेष्यासिद्धौ भवतः इत्युक्ते सम्बन्धासिद्धि मध्ये भेदः तत्र यथा
अनित्यं गगनं जन्यत्वे सति द्रव्यत्वात् इति तत्र द्रव्यत्वं गगने वर्तते चेदपि द्रव्यत्वस्य गगनेन सह सम्बन्धः वर्तते चेदपि जन्यत्वस्य सम्बन्धो नास्ति इति कृत्वा अत्र विशेषणासिद्धः इति एवं द्रव्यत्वे सति जन्यत्वम् इति हेतु निर्देशे सति तत्र द्रव्यत्वरूपविशेषणस्य सम्बन्धः वर्तते किं पक्षेण सह जन्यत्वरूपविशेष्यस्यैव सम्बन्धाभावः तत्र विशेष्यासिद्धः इति यथा अनित्यं गगनं जन्यत्वे सति द्रव्यत्वादिति द्रव्यत्वे सति जन्यत्वादिति च यत्र तु विशेषणं व्यावर्त्याभावात् व्यर्थमेव इति सम्बन्ध अनर्हं भवति सः व्यर्थविशेषणासिद्धः इति यत्र नाम तस्य वैयर्थ्यमेव वर्तते विशेषणस्य वैयर्थ्यमेव वर्तते तत्र सम्बन्धः अस्ति चेदपि व्यर्थविशेषणत्वात् व्यर्थविशेषणासिद्धः इत्युच्यते यथा घटः अनित्यः द्रव्यत्वे सति कृतकत्वात् इति अत्र कृतकत्वं द्रव्यत्वम् उभयं घटे वर्तते पक्षसम्बन्धः वर्तते हेतौ किन्तु तस्य व्यर्थविशेषणत्वमेव वर्तते इदानीं द्रव्यत्वस्य अनित्यत्वसाधनाय द्रव्यत्वस्य अपेक्षा नास्ति इति घटः अनित्यः द्रव्यत्वे सति कृतकत्वात् इत्युक्ते व्यर्थविशेषणासिद्धः भवति हेतुः एवं कृतकत्वे सति द्रव्यत्वादिति उच्यते चेत् व्यर्थविशेष्यासिद्धः भवति इति यदा तु हेतुः पक्षसम्बन्धित्वेन न प्रयुज्यते किन्तु आश्रयान्तरसम्बन्धित्वेन तदा व्यधिकरणासिद्धः इति यथा अनित्यो घटः तद्गुणस्य कृतकत्वात् अनित्यो घटः तद्गुणस्य रूपादीनां कृतकत्वात् घटस्य अनित्यत्वं यदि साध्यते तत्र किं भवति इदानीं तद्गुणस्य कृतकत्वादिति पक्षवृत्तितया हेतोः निर्देशः न कृतः इति कृत्वा एव अत्र दोषः अन्यथा किम् आश्रयस्य अनित्यत्वेन आश्रितस्य अनित्यत्वम् अनुमातुं शक्यते किन्तु अत्र कः आशयः नाम पक्षसम्बन्धित्वेन निर्देशः कर्तव्यः इति तावदेव अस्ति अनित्यो घटः तद्गुणस्य कृतकत्वादिति अत्र न घटाश्रितं कृतकत्वं किन्तु तद्गुणाश्रितम् इति व्यधिकरणासिद्धः तद्गुणाश्रितमेव कृतकत्वं न तु घटाश्रितम् इति कृत्वा दोषः यत्र पक्षात् व्यतिरेकाभावेन पक्षसम्बन्धित्वं नास्ति सः व्यतिरेकासिद्धः इति पक्षात् व्यतिरेकाभावेन इत्युक्ते विपक्षाभावेन इति वक्तुं शक्यते इति भाति पक्षात् व्यतिरेकाभावेन पक्षसम्बन्धित्वं नास्ति यथा अनित्यं गगनं गगनत्वात् इति न विपक्षाभावेन इति न किं वक्तव्यम् अनित्यं गगनं गगनत्वात् इति गगनयोर्मध्ये तादात्म्यसम्बन्धः वर्तते तर्हि सपक्षाभावेन इति स्याद् वा सपक्षाभावेन इति तु वक्तुं न शक्यते अनित्यत्वम् अन्यत्र प्रसिद्धमस्ति पक्षात् व्यतिरेक अभावेन पक्षसम्बन्धित्वं नास्ति इति अन्यत्र नास्ति किल गगनत्वम् अन्यत्र नापेक्षते खलु तद्वृत्तिधर्ममादाय अपि अनुमातुं शक्यते पक्षात् व्यतिरेक अभावेन पक्षसम्बन्धित्वं नास्ति अत्र आचार्यै किमुक्तम् इति नाम अत्र तादात्म्यसम्बन्धः एव गगनेन सह वर्तते अन्यत्र तादात्म्यसम्बन्धः तर्हि तत् किम् अत्यन्तभेदो नास्ति एवं पक्षात् भेदो नास्ति इति कृत्वा तथा हेतुनिर्देशः कर्तुं न शक्यते इति वा न शक्यते इति न वक्तव्यम् तत्र कः दोषः उच्यते व्यतिरेकासिद्धः इति सम्बन्धाभावः वर्तते इत्येव सम्बन्धासिद्धिः इति अत्र गगनस्वरूपात् अन्यत् गगनत्वं नाम नास्ति इति दोषः इति उक्तं किन्तु
तद् तथा न कर्तुं शक्यते वा इत्येव न ज्ञायते। त्यजतु। आम्, अत्र गगनस्वरूपात् अन्यत् गगनत्वं नाम नास्ति इति कृत्वा गगनत्वस्य व्यतिरेकासिद्धः इति दोषः, व्यतिरेकासिद्धिः इति दोषः। येषां स्वरूपादीनाम् अज्ञानासिद्धः, एतेषाम् इत्युक्ते स्वरूपासिद्धः, आशयासिद्धः, विशेषासिद्धः, विशेषणासिद्धः एवं रीत्या यद्यदुक्तं तस्य सर्वस्यापि ज्ञानाभावे तद्विषयकज्ञानं यदि नास्ति तदानीं किं ज्ञानं नास्ति चेत् अज्ञानासिद्धः, तद्विषयकः सन्देहः वर्तते चेत् सन्दिग्धासिद्धो वा भवति। येषां स्वरूपादीनाम् अज्ञाने अज्ञानासिद्धः सन्दिग्धासिद्धो वा भवति। यथा देवदत्तो बहुधनो भविष्यति तद्धेतुभूत अदृष्टशालित्वात् इति। तद्धेतुभूत अदृष्टशालित्वं देवदत्ते वर्तते वा न वा इति ज्ञातुं न शक्यते इति कृत्वा अत्र अज्ञानासिद्धः इति। देवदत्तः बहुधनः भविष्यति तद्धेतुभूत अदृष्टशालित्वात् इति। अत्र तादृश अदृष्टसद्भावे प्रमाणं नास्ति इति अज्ञातत्वम्। एवम् अग्निमान् पर्वतः धूमवत्वात् इत्येतावत् प्रयोगे अनुपदर्शितव्याप्तिकत्वात् व्याप्त्यज्ञानासिद्धिः, अज्ञानासिद्धः इति। अत्र पर्वतो वह्निमान् धूमवत्वात् महानसवत् इति व्याप्तिदर्शनं कुत्र जातम् इति नोक्तम् इति कृत्वा व्याप्तिज्ञानाभावादेव अत्र असिद्धिर्भवति इति उच्यते, अज्ञानासिद्धिर्भवति इति। अग्निमान् पर्वतः धूमवत्वात् इत्येतावत् प्रयोगे अनुपदर्शितव्याप्तिकत्वात् व्याप्त्यज्ञानासिद्धिः। एवमेव सन्दिग्धविशेषणासिद्धादयः अपि अज्ञानासिद्धभेदाः ऊहितव्याः। अत्रापि विशेषणासिद्धः विशेष्यासिद्धः इति भेदः अज्ञानासिद्धौ एवं सन्दिग्धासिद्धौ च कर्तव्यम् इति। तार्किकास्तु पक्षे हेतुस्वरूपाभावः एव स्वरूपासिद्धिरिति सम्बन्धासिद्धस्य स्वरूपासिद्धत्वमाहुः। सम्बन्धासिद्धे एव तार्किकमते स्वरूपासिद्धिः इति। पक्षे हेतुस्वरूपाभावे एव स्वरूपासिद्धिरिति पक्षसम्बन्धासिद्धस्य स्वरूपासिद्धित्वमाहुः। तदयुक्तं सर्वज्ञत्वादेः स्वरूपमेव क्वचिदपि नास्ति, चाक्षुषत्वादेस्तु पक्षसम्बन्धमात्रं नास्ति इति पृथक्त्वप्रतीतेः। नाम सर्वज्ञत्वस्य एवं चाक्षुषत्वस्य च तार्किकमते स्वरूपासिद्धिरेव भवति, किन्तु अत्र नाम प्रतीतौ वैलक्षण्यं वर्तते इति कृत्वा दोषेऽपि वैलक्षण्यम् अपेक्षते इति एतेषाम् आशयः। सर्वज्ञत्वात् हेतुप्रसिद्धिः इति वदति नैयायिकरीत्या। तत् स्वरूपासिद्धिरिति नोच्यते वा? न सर्वज्ञत्वं यदि कुत्रापि न प्रसिद्धं तर्हि हेतुप्रसिद्धिः। नैयायिकरीत्या आम्, तत्र संज्ञायामेव भेदः किमपि नास्ति। एवमेवम् एवं सर्वज्ञत्वादेः स्वरूपमेव क्वचिदपि नास्ति, चाक्षुषत्वादेस्तु पक्षसम्बन्धमात्रं नास्ति इति पृथक्त्वप्रतीतेः। एते च असिद्धभेदः। तत्र स्वरूपासिद्धिः इति शब्दस्तु स्वरूपस्य सिद्धिः इति अर्थे स्वारस्यम्। एवमेवम् एते च असिद्धभेदाः यदा अन्यतरस्यैव वादिनः असिद्धाः भवन्ति तदा अन्यतरासिद्धाः इत्युच्यन्ते। तत्र बुद्धो मोहरहितः सर्वज्ञत्वादित्युक्तौ अस्माकमेव असिद्धः इति। तार्किकाणां सर्वज्ञत्वं नासिद्धं, प्रसिद्धमस्ति ईश्वरे इति कृत्वा सर्वज्ञत्वरूपहेतुः अस्माकं मते एव असिद्धः इति कृत्वा अन्यतरासिद्धः भवति इति। एवम् उभयोरप्यसिद्धौ उभयासिद्धता वेदितव्या। उभयोरपि असिद्धः हेतुः यदि प्रयुज्यते तर्हि किम् उभयासिद्धः भवति हेतुः। यथा
शशः हिंस्रः विषाणत्वात् इति। अत्र किन्तु विषाणत्वम् अप्रसिद्धं नास्ति खलु, उभयोरपि असिद्धः उभयासिद्धः इत्युच्यते, किन्तु विषाणत्वरूपहेतुः अप्रसिद्धः नास्ति। शशे विषाणत्वरूपसम्बन्धस्यैव अत्र असिद्धिः, सम्बन्धः सिद्धः इति वक्तव्यम्। एवं शशो हिंसः विषाणत्वात् इति अथ विरुद्ध, इदानीं विरुद्धस्य निरूपणं। स च एतावता किम् असिद्धनिरूपणं जातं। स च बाधकः इत्येवं वार्तिके व्यपदिश्यते द्विधा चासौ स्वरूपस्य विशेषस्य च बाधनात्। विरुद्धहेतुः वार्तिके बाधकहेतुः इत्युच्यते इति। स च बाधक इत्येवं वार्तिके व्यपदिश्यते द्विधा चासौ स्वरूपस्य विशेषस्य च बाधनात्। स्वरूपस्य बाधनात् इत्युक्ते साध्यस्वरूपस्य बाधनात् साध्यविशेषस्य बाधनात् हेतोः विरुद्धत्वं भवति इति। तत्र साध्यविपरीतव्याप्तः साध्यस्वरूपविरुद्धः, साध्यविपरीतेन साध्याभावेन व्याप्तः हेतुः साध्यस्वरूपेण विरुद्धः इति कृत्वा स्वरूपविरुद्धः इत्युच्यते। यथा शब्दो नित्यः कृतकत्वादिति। अत्र नित्यत्व अभावेन अनित्यत्वेन सह व्याप्तः भवति कृतकत्वम् इति कृत्वा कृतकत्वहेतुः साध्यस्वरूपस्य स्वरूपेण विरुद्धः इति। शब्दो नित्यः कृतकत्वादिति। अत्र नित्यत्वविपरीतेन अनित्यत्वेन व्याप्तं कृतकत्वम् इति नित्यत्वं प्रति विरुद्धत्वात् तस्य बाधकं भवति, नाम किं नित्यत्वस्य बाधकं भवति कृतकत्वम् इति कृत्वा कृतकत्वरूपहेतुः साध्यस्वरूपविरुद्धः इति। साध्यविशेषस्य विपरीतेन विशेषेण व्याप्तः विशेषविरुद्धः इति। साध्यस्य सर्वांशेन विरोधः नास्ति, साध्यस्वरूपस्य विरोधः, साध्यस्वरूपेण विरोधः नास्ति, किन्तु किं साध्यैकदेशेन सह विरोधः वर्तते इति। यथा क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति। अत्र सकर्तृकत्वम् उच्यते, साध्यते। अत्र सकर्तृकत्वम् इदानीं शरीरित्वं यत्र वर्तते तत्रैव सकर्तृकत्वं दृष्टमस्ति इति कृत्वा अशरीरि कर्ता सिद्धेदिति कृत्वा खलु तत् किम् अनुमानप्रयोगः क्रियते। अत्र अशरीरिकर्तर्य कार्यत्वं न सिद्धम् इति कृत्वा सर्वांशेन साध्यस्य स्वरूपेण सह विरोधः नास्ति, किन्तु एकदेशेन सह विरोधः वर्तते इति। यथा क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति। अत्र साध्यस्य क्षित्यादिकर्तुः अशरीरित्वं नाम विशेषः, इत्युक्ते साध्यैकदेशः इति। तस्य विपरीतेन शरीरित्वरूपेण विशेषेण व्याप्तं घटादिषु कार्यत्वं दृष्टम् इति अशरीरित्वस्य बाधकं भवति। अशरीरित्वस्य विपरीतेन शरीरित्वेन सहैव कार्यत्वस्य व्याप्तिर्वर्तते इति कृत्वा कार्यत्वरूपहेतुः अशरीरित्वस्य विरुद्धं भवति, अशरीरित्वस्वरूपेण सह विरुद्धः भवति इति कृत्वा अयं विरुद्धः हेतुः। तस्य विपरीतेन शरीरित्वरूपेण विशेषेण व्याप्तं घटादिषु कार्यत्वं दृष्टम् इति अशरीरित्वस्य बाधकं भवति। अशरीरित्वबाधे च कर्तृमत्तापि बाध्यते, प्रत्यक्षात् सशरीरित्वविशेषे बाधिते सति। अशरीरित्वमादाय स्थास्यामीति कृतोद्यमा कर्तृमत्ता हि तस्यापि बाधे नश्येत् निराश्रयाः। इत्थं साध्यनिरोधित्वाद् एष दूषणमेव नः अजानद्भ्यस्तार्किकेभ्यो अयमञ्जलिः। अशरीरित्वबाधे एवं रीत्या नाम कार्यत्वरूपहेतुः विरुद्धः भवति इति कृत्वा अशरीरित्वं बाधितं भवति, अशरीरिकर्तृकत्वं बाधितं भवति इति आशयः। तेन किं भवति, सकर्तृकत्वमपि बाधितं भवति। अशरीरित्वबाधे च कर्तृमत्तापि बाध्यते, प्रत्यक्षात् सशरीरित्वविशेषे बाधिते सति। तत् कथं बाध्यते इत्युक्ते शरीरवत् शरीरिकर्तृकत्वमेव प्रत्यक्षेण सिद्धं,
इति कृत्वा प्रत्यक्षात् सशरीरित्वविशेषे बाधिते सति अशरीरित्वमादाय स्थास्यामि इति कृतोद्यमाः किं तार्किकाः अशरीरित्वमादाय किं सकर्तृकत्वं किं साधयिष्यामि इति प्रवृत्ताः किन्तु तदिदानीं बाध्यते इति कर्तृमत्ता हि तस्यापि बाधे नश्येत् निराशयः तर्हि तत्र अशरीरित्वमपि बाधितं भवति कर्तृमत्ता अपि बाधितं भवति कर्तृमत्ता अपि बाधिता भवति इति वक्तव्यं खलु कर्तृमत्ता हि तस्यापि बाधे नश्येत् निराशयः इत्थं साध्यनिरोधित्वा एतावदेव वर्तते जातम् इत्थं साध्यनिरोधित्वात् एष दूषणमेव नः तमीदृशम् एवं रीत्या नाम इदम् अज्ञात्वा एवं क्रियते इति कृत्वा तार्किकेभ्यो अयम् अञ्जलिः इति तेषां दूषणं क्रियते इत्थं साध्यनिरोधित्वात् एष दूषणमेव नः तमीदृशम् अजानद्भ्यः तार्किकेभ्यो अयम् अञ्जलिः इति विरुद्धनिरूपणं जातम् अञ्जलिः इति उपहासः एवमेवम् उपहासः अस्तु अञ्जलिः इत्युक्ते तिलाञ्जलिः इत्यर्थे वा?